नमो नमः। अवज्ञया न दातव्यम्। अवज्ञा नाम यत्र मानः नास्ति, सम्मानः नास्ति, अस्माकं कृते सम्मानः न भविष्यति, तत्र एव तस्मै जनाय, तस्यै एव महिलायै दानं न दातव्यम्। अवज्ञायाः आत्मानं सुरक्षितं कर्तुम्, अपमानात् वञ्चयितुं। पुनश्च कुत्र न दातव्यं? पुनश्च तत्र न दातव्यं यत्र परिहासः भवति, यत्र अस्माकं सम्मानः नास्ति, जनाः छलेन किमपि किमपि वदिष्यन्ति, तत्र एव उपस्थितेभ्यः जनेभ्यः, उपस्थिताभ्यः स्त्रीभ्यः वा विदुषेभ्यः वा विद्युद्वरेभ्यः वा न दातव्यं, यत्र अपमानः भवति। यदि दानम् अस्ति, बहुमूल्यं भवन्तः चिन्तयन्ति, तदा तद्दानम् अवश्यं निन्दायाः उपरि गमिष्यति, परिहासस्य उपरि गमिष्यति। तत्र अनादरः चेत्, परिहासः चेत् न एव किमपि दानं दातव्यम्। एतादृशं दानं सात्विकं न भविष्यति, पुण्यकरं न भविष्यति, आत्मसन्तोषकरं न भविष्यति। अस्तु एव। नमो नमः इति प्राणानन्दरथः।